माता महा महस्तदपितामहं कारणं जगतां वन्दे कंठादुपरिवारणम् सर्वेभ्यो नमस्काराः अध्यतनीये श्लोके यस्य कस्यापि वस्तुनः मूल्यं जनस्य अवस्थानुसारेण न्यूनम वा अधिकं वा भवेदिति प्रतिपादयति कविः श्लोकं पठामः परिक्षीणः कश्चित् स्पृहयति यवानाम् प्रसृतये सपश्चात् सम्पूर्णः कलयति धरित्रीं तृणसमाम् अतश्चानैकान्त्यात् गुरुलघुतयार्थेषु धनिनामवस्थावस्तूनि प्रथयति च सङ्कोचयति च पुनः परिक्षीणः कश्चित् स्पृहयति यवानाम् प्रसृतये स पश्चात् सम्पूर्णः कलयति धरित्रीं तृणसमाम् अतश्चानैकान्त्याद्गुरुलघुतयार्थे षु परिक्षीणः कश्चित् स्पृहयति यवानाम् प्रसृतये सः पश्चात् सम्पूर्णः कलयति धरित्रीम् तृणसमाम् अतः च अनेकान्त्यात् गुरुलघुतया अर्थेषु धनिनाम् अवस्थावस्तूनि कश्चित् परिक्षीणः यवानां प्रसृतये स्पृहयति कश्चित् कोऽपि पुरुषः कोऽपि मनुष्यः परिक्षीणः दरिद्रः सन् परीक्षीणः सन् निर्धनः सन् किम् वाञ्छति कस्मै स्पृहयति इति चेत् यवानाम् प्रसृतये स्पृहयति यवाख्यधान्यविशेषाणाम् इत्यस्य यवाख्यधान्यविशेषाणाम् प्रसृतये कङ्क्षते प्रसृतिः इत्यस्य हेण्ड्फुल् है। इत्यर्थः दरिद्रः कोऽपि तदनन्तरम् पश्चात् कालान्तरे सः

धनिकः सन् कालान्तरे सः एव धनिकः भूत्वा धरित्रीं तृणसमां कलयति समस्तां पृथ्वीं तृणसमां गणयति कलयति इत्यस्य गणयति चिन्तयति समस्ताम् पृथ्वीम् तृणवत्तुच्छाम् कलयति गणयति धनमदेन तथा आलोकयति इति भावः अर्थात् किम् पूर्वं यदल्पं प्रसृतिधान्यमपि सामान्यतया यस्य यस्य पुरुषस्य सामान्यतया प्रसृतिधान्यं यदासीत् तदपि यस्य अल्पम् आसीत् सः एव पुरुषः कालान्तरे लक्ष्मीमदेन पृथ्वी

अनेन गुरुतया काङ्क्षितम् परन्तु कालान्तरे धनमदेन सामान्यतया सर्वैः या पृथ्वी गुरुतया दृश्यते ताम पृथ्वीं सः धनिकः भूत्वा तृणसमानं कलयति इत्युच्यत अतः च अर्थेषु अनेकान्त्यात् अतः च अर्थेषु अनेकान्त्यात् गुरुलघुतया धनिनामवस्था वस्तूनि प्रथयति च सङ्कोचयति च अनेकान्त्यम् इत्यस्य अनियतरूपम् इत्यर्थः तात् था, इदमित्थम् इति निश्चय निश्चयितुम् यदयुक्तं भवति तदनियतम् भवति नॉट फिक्स्ड इत्यर्थः अनियतम इत्यस्य नॉट फिक्स्ड नियतम इत्युक्ते फिक्स्ड इदमित्थं इति निश्चयितुं अस्य विषये निश्चयितुं शक्यते तत नियतम भवति यस्य विषये इदमित्थमिति निश्चयितुं न शक्यते तद अनियतम इत्युचते वस्तुनां गुरुत्वं लघुत्वं वा नियतम नास्ति

वस्तुनाम मूल्यं मनुष्यणां अवस्थायेव निर्णयति अवस्था वस्तुनी वर्धयति अथवा लघु करोति अवस्था विशेषेण मूल्यं वर्धते अथवा क्षीयते वास्तविक रूपेण स्वतः एव वस्तुनी गुरुनी अथवा लघुनी न भवन्ति यतोहि दरिद्रस्य यवानाम् प्रसृतिः दरिद्रेण गुरुतया दृश्यते परन्तु धनिकेन सम्पूर्णा पृथ्वी तृणवत् दृश्यते इत्यतः वास्तविकरूपेण वस्तूनि गुरूण्यथवा लघूनि न भवन्ति धनवताम् स्थितिरेव धनिनाम् अवस्था एव धनवताम् स्थितिः एव वस्तूनि प्रथयति प्रथयति इत्यस्य करोति इत्यर्थः प्रथयति अथवा सङ्कोचयति अथवा अल्पीकरोति स्वतः वस्तूना वस्तु वस्तूनाम् मूल्यम् इति नास्ति इत्येव श्लोकस्य भावः वृत्तं तु शिखरिणी वृत्तम् जानीमः एव बहवः श्लोकः अस्माभिः दृष्टाः अस्तु विरमामि धन्यवादाः